श्री उमा महेश्वर स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां वीरेञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जय विग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पंचाक्षरी पंजररंजिताभ्यां प्रपंच सृष्टि स्थिति संहृताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां अतिसुंदराभ्यां अत्यन्तमासक्तहृदम्बुजाभ्यां अशेषलोकैकहितङ्कराभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां अशुभापहाभ्यां अशेषलोकैकविशेषिताभ्यां अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रवीन्द्रवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धरभ्यां जरामृतेभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहाकालकवचम्। श्रीभैरवोवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यातिगुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदनित्यं मोक्षैककारणाय वेधसे महाभयहरं
भविष्याय महेश्वर प्रदाय विभवे सदा कवचास्य देवीहिताय धूम्राय भैरव ईरितः यान पराजिते इत्युक्तम् महाकालस्य देवता कूर्जबीजं पराशक्तिस्तारं कीलकमीरितां धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् ॐ ह्रां शिरः पातु मे कालः ललाटे ह्रीं सदा मम हंकारकं प्रतीचां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येनसौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वह्निश्च मां पातु देवदत्तस्य भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकां शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमेव्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्धगः पातु पूर्वे संहार भैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च सदलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमवाप्नोति सोचिरान् मृत्युमवाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवो भूर्जे लिखिद्वर्म स्वयंभुः कुसुमास्त्रजं कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्धनि वा बाहो प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवात् श्रीमहामृत्युञ्जय कवचं भैरवोवाच।
शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तौ प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता ओम बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवते ओम जुं सह ह्रूं शिरः पातु देवो मृत्युंजयो मम ओम श्रीं शिवो ललाटं मे ओम ह्रौं भ्रुवो सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दे मेतवाच्छुत्रे त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृत् ओष्ठौ मे कृतिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारणासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु श्रीष्णं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् ऊरु मेन्धकघातकः जागरूकोऽवताञ्जानो जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारे पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्त मघूरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातमृतेश्वरः पूर्वे बलविकरणौ दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ईशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जों महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु ॐ जुं सह ह्रूं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं
य इदं च पठेन्मन्त्रे कवचं वार्चयेत्ततः तस्य हस्ते महादेवे त्र्यम्बकाष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखे पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यां सिद्धं प्रदं गुह्यं गोपनीयं सयोनिवत् श्री उमा महेश्वर स्तोत्रम् नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां वीरेञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्द्रवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां जटिलन्धरभ्यां जरामृतेभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां
स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहाकालकवचम्। श्रीभैरवोवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यातिगुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदनित्यं मोक्षैककारणाय वेधसे महाभयहरं देवी हविष्यामहेश्वरप्रदं विभवे सदा कवचास्य देवीहिताय धूम्राय भैरव ईरितः यान पराजितछन्द इत्युक्तं महाकालस्य देवता कूर्जबीजं पराशक्तिस्तारं कीलकमीरितां धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम् ॐ ह्रां शिरः पातु मे कालः ललाटे ह्रीं सदा मम हम कारकं प्रतीचां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येनसौ मम ह्रींकारं हृदयं पातु रम्मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वह्निश्च मां पातु देवदत्तस्य भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकां शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमेव्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्धकः पातु पूर्वे संहार भैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदुक्षु च सदलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमवाप्नोति सोचिरान् मृत्युमवाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद्भवेत्
गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवो भूर्जे लिखिद्वर्म स्वयंभुः कुसुमास्त्रजं कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्धनि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवात् श्रीमहामृत्युञ्जय कवचं भैरवोवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तौ प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता ओम बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवते ओम जुं सह ह्रौं शिरः पातु देवो मृत्युंजयो मम ओम श्रीं शिवो ललाटं मे ओम ह्रौं भ्रवो सदा शिवः नीलकण्ठोऽवतान्नेत्रे कपर्दे मेतवाच्छुत्रे त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृत् ओष्ठौ मे कृतिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारणासनः सर्वः पातु तथा नाभिं शूले पृष्ठं ममावतु श्रीष्णं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् ऊरु मेन्धकघातकः जागरूकोऽवताञ्जानो जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारे पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्त मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातमृतेश्वरः पूर्वे बलविकरणौ दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ईशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु
महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मामहोदयः सर्वदा सर्वतः पातु ॐ जुं सः ह्रुं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन्मन्त्रे कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकाष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यां सिद्धं प्रदं गुह्यं गोपनीयं स्वयोनिवत् श्री उमा महेश्वरी स्तोत्रम् नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां वीरेञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जय विग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्द्रवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां
नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां जटिलान्धरभ्यां जरामृतेभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहाकालकवचं श्रीभैरवोवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यातिगुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं मोक्षैककारणाय वेधसे महाभयहरादिने हविष्यामहेश्वरप्रदं विभवे सदा कवचास्य देवीहिताय धूम्राय भैरव ईरितः यान्न पराजिते छन्द इत्युक्तं महाकालस्य देवता कूर्जबीजं पराशक्तिस्तारं कीलकमीरितां धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् ॐ ह्रां शिरः पातु मे कालः ललाटे ह्रीं सदा मम हंकारकं प्रतीचां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रींकारं हृदयं पातु रम्मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी हिंकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वह्निश्च मां पातु देवदत्तस्य भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकां शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्य मे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्धगः पातु पूर्वे संहार भैरवः
दिगंबरः शमशानस्थः पातु दिक्षु विदुक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमवाप्नोति सोचिरान् मृत्युमवाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत् सुकवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवो भूर्जे लिखिद्वर्म स्वयंभुः कुसुमास्त्रजं कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्धनिवा बाहो प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवात् श्रीमहामृत्युञ्जय कवचं भैरवोवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तौ प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता ओम बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवते ओम जुं सह ह्रूं शिरः पातु देवो मृत्युंजयो मम ओम श्रीं शिवो ललाटं मे ओम ह्रौं भ्रवो सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दे मेतवाच्छुत्रे त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृत् ओष्ठौ मे कृतिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारणासनः सर्वः पातु तथा नाभिं शूले पृष्ठं ममावतु श्रीष्णं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् ऊरुमेन्धकघातकः जागरूकोऽवताञ्जानो जङ्घे मे कालभैरवः
गुल्फोपायाज्जटाधारे पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्त मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ईशान्यामेश्वरः पायात् आग्नेयामग्निलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जों महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु ॐ जुं सः ह्रुं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्रे कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकाष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखे पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यां सिद्धं प्रदं गुह्यं गोपनीयं सयोनिवत् श्री उमा महेश्वर स्तोत्रम् नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्यां
अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपुर्धराभ्यां कैलासशैलास्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्द्रवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां जटिलन्धरभ्यां जरामृतेभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहाकालकवचम् श्रीभैरवोवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यातिगुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदनित्यं मोक्षैककारणाय वेधसे महाभयहरं दिने हविष्यायैश्वर्यप्रदं विभवे सदा कवचास्य देवीहिताय धूम्राय भैरव ईरितः यान्न पराजितेन्द्र इत्युक्तं महाकालस्य देवता कूर्जबीजं पराशक्तिस्तारं कीलकमीरितां धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् ॐ ह्रां शिरः पातु मे कालः ललाटे ह्रीं सदा मम हंकारकं प्रतीचां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येनसौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी हिंकाररूपिणी
अव्यान्मे लिंगदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वह्निश्च मां पातु देवदत्तस्य भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकां शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि महाकालः पश्चिमेव्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्धगः पातु पूर्वे संहार भैरवः दिगंबरः शमशानस्थः पातु दिक्षु विदुक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमवाप्नोति सोचिरान् मृत्युमवाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवो भूर्जे लिखिद्वर्म स्वयंभुः कुसुमास्त्रजं कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्धनि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणे गृहमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवात् श्रीमहामृत्युञ्जय कवचं भैरवोवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तौ प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता ओम बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवते ओम जुं सह ह्रूं शिरः पातु देवो मृत्युंजयो मम ओम श्रीं शिवो ललाटं मे ओम ह्रौं भ्रुवो सदा शिवः नीलकण्ठोऽवतान्नेत्रे कपर्दे मेतवाच्छुत्रे त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृत् ओष्ठौ मे कृतिकाम्बरः
हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धो स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारणासनः सर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु श्रीष्णं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायात् ऊरुमेन्धकघातकः जागरूको वताञ्जानो जङ्घे मे कालभैरवः गुल्फो पायाज्जटाधारे पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्त मघूरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातमृतेश्वरः पूर्वे बलविकरणौ दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ईशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जों महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु ॐ जुं सह ह्रुं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्रे कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकाष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखे पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यां सिद्धं प्रदं गुह्यं गोपनीयं सयोनिवत्